ಎಲ್ಲರಿಗೂ ಎ ಆರ್ ಭಾರ್ಗವ ಚಾನೆಲ್ಗೆ ಸ್ವಾಗತ ಇವತ್ತಿನ ವಿಡಿಯೋದಲ್ಲಿ ಸೌಂದರ್ಯ ಲಹರಿಯ ಕೊನೆಯ ಐದು ಶ್ಲೋಕಗಳನ್ನ ಕೇಳೋಣ ಕಲದ್ರಂ ವೈದಾತ್ರಿಯೋ ಕೋವಾ महादेवं हित्वा तव सति सती नाम चरमे तुजाभ्यामासङ्गः पुरवकतरोरपि असुलभः निरामाहुर्देवीं गृहिण द्रहिन गृहिणी आगमविदो हरे पत्नी पद्मा हरसरचरीम् अद्रितनया तुरीया कापि त्वं दुरनिगमनिसीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले मातः कथयकलिता आलत्तकरसं पिबेयं विद्याति तव चरणनिर्णे जनजलम् प्रकृत्यामुपानानपि च कविता कारणतया तदा दत्ते वाणीं मुखकमला ताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरसे रते पातुव्रत्यं क्षिथिलयति रम्येण वपुषा चिरं जीवन्नेवः शपितपशुपाशुव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्वजनवान् प्रदीपज्वालाभिः दिवसपरनीराजनविधिः सुधासूतेश्चन्द्रोपल जललवैरग्यरचना स्वकीयैरम्बोभिः सलिलनिधिसौहित्यतरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम्

ಈ ವಿಡಿಯೋ ನಿಮಗೆ ಇಷ್ಟವಾಗಿದ್ದಲ್ಲಿ ಎ ಆರ್ ಭಾರ್ಗವ ಚಾನೆಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಎಲ್ಲರಿಗೂ ತಿಳಿಸಿ